इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी सदने विपक्षीणां सांसदानां कोलाहलमध्ये राष्ट्रपतेः अभिभाषणे धन्यवादप्रस्तावे लोकसभायां प्रत्युत्तरं प्रदत्तवान्। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रिय जनतान्त्रिक संयुतेः सदस्यान् निवेदितवान् यत् तैः संसदीय लोकतन्त्रस्य सिद्धान्ताः स्थापनीयाः, उचिताचरणस्य च प्रदर्शनं करणीयम्। असमराज्ये जलौघस्थितिः गभीरा। 19 जनपदानां 6 लक्षं जनाः प्रभाविताः। गुजरात, उत्तराखण्ड, बिहार राज्येषु अतिवृष्टिः समंकिता। अपि च ब्राजीलदेशस्य दक्षिणीय राज्ये रियो ग्रांड डो सुल इत्यत्र जलप्लावेन, भूस्खलनेन च न्यूनातिन्यूनं 9,70,100 जनाः मृत्युम् उपगताः, 33 च जनाः विलुप्ताः सन्ति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रोक्तवान् यत् तस्य सर्वकारः सम्पूर्णतया भारतं प्रथमम् इति आदर्शवाक्येन पथप्रदर्शितः अस्ति। सहैव भ्रष्टाचार विरुद्धं शून्यसहिष्णुतायाः तस्य नीतयः सद्यः जाते लोकसभा निर्वाचने जनैः समर्थनप्राप्ताः सन्ति। सः अवदत् यत् तस्य सर्वकारेण तुष्टीकरणेन विना सर्वेभ्यः न्यायस्य नीतिः स्वीकृता अस्ति। श्रीमोदिना लोकसभायां द्वयोः सदनयोः संयुक्तसभायां राष्ट्रपति द्रौपदी मुर्मू वर्यायाः धन्यवादप्रस्तावस्य उत्तरं प्रयच्छता एतदुक्तम्। विपक्षं लक्ष्यं कृत्वा प्रधानमन्त्रिणा उक्तं यत् सः तेषां दुःखम् अवगन्तुं शक्नोति, यतः दुर्सूचनाप्रसारणं कृत्वा अपि लोकसभानिर्वाचने विपक्षः पराभूतः। श्रीमोदी सामान्यनिर्वाचनेषु परिपक्वतां प्रज्ञां च प्रदर्शितुं देशस्य जनानां प्रशंसाम् अपि अकरोत्। सः अवदत् यत् जनाः तस्य सर्वकारस्य नीतिषु, अभिप्रायेषु, समर्पणे च विश्वसन्ति। अतः एव ते तृतीयवारं एनडीए दलं सत्तां प्रापयितुं मतदानं कृतवन्तः। श्रीमोदी प्रोक्तवान् यत् सबका साथ सबका विकास इति मन्त्रेण सह तस्य सर्वकारः कार्यरतो विद्यते। यदा प्रधानमन्त्री सदने स्वभाषणं ददाति स्म तदा विपक्षस्य सांसदाः विभिन्न विषयान् अधिकृत्य विरोधप्रदर्शनं कृतवन्तः। सभापतिः ओम बिरला विपक्षिदलानाम् आचरणं प्रति अप्रसन्नतां प्रकटयन् सदने व्यवस्थां स्थापयितुम् आग्रहम् अपि कृतवान्, परन्तु ते उद्घोषान् कुर्वन्ति स्म। प्रधानमन्त्री अद्य राष्ट्रिय लोकतान्त्रिक संयुतेः सांसदान् संसदः नियमानाम् अनुपालनाय, संसदीय लोकतन्त्रस्य सिद्धान्तान् स्थापनाय, अनुकूलाचरणस्य प्रदर्शनाय च निवेदितवान्। श्रीमोदी अद्य प्रातः नवदिल्ल्याम् एनडीए दलस्य उपवेशनं सम्बोधयन् इमां वार्तां कथितवान्। उपवेशनानन्तरं वार्ताहरान् सम्बोधयन् संसदीय कार्यमन्त्री किरण रिजिजुः सूचितवान् यत् प्रधानमन्त्री सर्वेभ्यः एनडीए सांसदेभ्यः उचिताचरणं प्रति निज मार्गदर्शनम् अपि अयच्छत्। श्री रिजिजुः पुनः प्रोक्तवान् यत् प्रधानमन्त्री सबलं प्रत्यपादयत् यत् प्रत्येकं सांसदः देशसेवायै नागरिकैः चितः जातः, यो हि केनापि दलेन सम्बद्धो वर्तते। राष्ट्रसेवा एव तस्य कर्तव्यं भवति। प्रधानमन्त्री सांसदान् जल, पर्यावरण, सामाजिक क्षेत्रेषु विशेषज्ञतां विकसितुम् अपि प्रोत्साहितवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। दक्षिण-पश्चिमीय वर्षर्तुः सम्पूर्णे देशे आच्छादितः। भारतर्तु विज्ञानविभागेन संसूचितं यत् राजस्थान, हरियाणा, पंजाब राज्येभ्यः वर्षर्तुप्रभावः अग्रे प्रसरितः। गुजरात, बिहार, असम, मेघालय राज्यानां
केषुचित् भागेषु महती वृष्टिः जाता। मध्यप्रदेश, महाराष्ट्र, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, उत्तरप्रदेशेष्वपि अतिवृष्टिः समभवत्। ऋतुविज्ञान विभागेन अग्रे प्रख्यापितं यत् आगामिषु 5 दिवसेषु उत्तर पश्चिम पूर्वोत्तर भारते सक्रियतया वर्षर्तुः प्रवर्धते। असमराज्ये जलौघस्थितिः गभीरा जाता, येन हि 19 जनपदानां 6 लक्षाधिकं जनाः जलौघप्रभाविताः जाताः। अपरत्र उत्तराखण्डराज्याय ऋतुविभागेन कुमाऊं क्षेत्रस्य अत्यधिकवृष्ट्या रक्तवार्णिकी सञ्चेतना प्रसारिता। कुमाऊं मण्डलस्य सर्वेषु विद्यालयेषु आंगनवाड़ी केन्द्रेषु च अवकाशः अपि घोषितः। तत्रैव अरुणाचलप्रदेशेऽपि नैरन्तर्येण जायमानया वृष्ट्या सामान्यं जनजीवनं प्रभावितं भवतीति। भारतीय प्रतिभूति विनिमय प्राधिकरणेन अडानी एंटरप्राइजेज लिमिटेड इत्यस्य विपण्यंश व्यापारस्य उल्लंघनम् अधिकृत्य हिंडनबर्ग रिसर्च, नाथन एंडरसन, मार्क किंगडन चेत्यादिभ्यः संस्थाभ्यः सूचनादेशपत्रं प्रदत्तम्। मार्क किंगडन मॉरिशस्थः विदेशी पोर्टफोलियो निवेशकः अस्ति। 46 पृष्ठानां सूचनादेशपत्रे सेबी इत्यनेन आरोपः प्रख्यापितः यत् हिंडनबर्ग एंडरसन संस्थे सेबी अधिनियमान्तर्गतं नियमानाम् उल्लङ्घनम् अकुरुताम्। भाजपा दलस्य सांसदया बासुरी स्वराज इत्यनया अद्य लोकसभायां संयुक्त अधिवेशनस्य राष्ट्रपतेः अभिभाषणे सदनस्य मध्ये विपक्षस्य नेतुः राहुल गान्धिनः टिप्पणी विरुद्ध सूचनादेशः प्रस्तुतः। यदा सदनस्य कार्याचरणम् आरब्धं तदा राहुल गान्धिना स्वभाषणे अनेकानि मिथ्या वक्तव्यानि कृतानि इति आरोपं कृत्वा बांसुरी स्वराजः सूचनादेशं प्रस्तुतम् अकरोत्। श्रीगान्धिनः काश्चन टिप्पण्यः तथ्यतः अशुद्धाः, भ्रामकाः च सन्ति। अस्मिन् विषये आवश्यकं कार्याचरणम् अपेक्षते इति सा प्रोक्तवती। ऑस्ट्रेलिया सर्वकारेण विदेशी छात्रेभ्यः प्रदीयमानस्य विद्यार्थी प्रवेशानुज्ञापत्रस्य शुल्कं द्विगुणी ततोपि अधिकं कुर्वता $1600 परिमितं कृतम् अस्ति। अनेन निर्णयेन ऑस्ट्रेलियायां पठनेच्छुकाः लक्षाधिकाः भारतीय छात्राः प्रभाविताः भविष्यन्ति। अनेन निर्णयेन छात्रेषु आक्रोशः अस्ति। अपरं महत्वपूर्ण परिवर्तनानन्तरम् अधुना समुद्रयात्रा आज्ञापत्रावेदनानि अनुमतानि न भविष्यन्ति। आवेदकैः अधुना ऑस्ट्रेलियया नैव अपितु विदेशेन प्रवेशानुज्ञापत्रावेदनं करिष्यते। अनेन अस्थायी स्नातकाः आगन्तुकाः च अधुना ऑस्ट्रेलियायां निवसन्तः छात्रानुज्ञापत्राय आवेदनं न कर्तुं शक्ष्यन्ति। ऑस्ट्रेलिया सर्वकारेण जुलाई मासस्य 1 दिनाङ्कात् आरभ्य अस्थायी स्नातक प्रवेशानुज्ञापत्रस्य आवेदनं कुर्वतां छात्राणाम् आयुसीमा 50 ततः अपचित्य 35 वर्षस्य कृता अस्ति। कनाडा, न्यूजीलैंड, अमेरिका, ब्रिटेन प्रभृतिषु देशेषु ऑस्ट्रेलियायाः प्रवेशानुज्ञापत्रावेदनं शुल्कं सर्वाधिकम् अस्ति। बैरिल झंझावातः अद्य विनाशकारी झंझावातस्य रूपे परिवर्तितः अस्ति। अमेरिकायाः राष्ट्रिय झंझावात केन्द्रस्य अनुसारम् अस्य प्रभावेण भवनानि क्षतिग्रस्तानि जातानि। अपरत्र ग्रेनेडा इत्यस्य कराइकौ द्वीपक्षेत्रे भूस्खलनं सञ्जातम् अस्ति। कजाखस्तान देशस्य अध्यक्षतायां शंघाई सहयोग संगठन परिषदः 24तमम् उपवेशनम् अस्य मासस्य 4 दिनाङ्के समायोज्यते। विदेशमन्त्री डॉ एस जयशंकरः अस्तानायां शंघाई सहयोग संगठन सम्मेलने भारतीयदलस्य नेतृत्वं करिष्यति। सम्मेलनेऽस्मिन् वैश्विकनेतारः संगठनस्य व्यतीतानां 20 वर्षाणां समीक्षां विधास्यन्ति इति वार्ताः।